नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे सर्वेषां भवतां स्वागतम् अस्ति। अद्य 90+100तमः पाठः प्रारभ्यते। विगते पाठे ऋणि गतिप्रापणयोः इति धातोः सर्वेषु लकारेषु रूपाणि निगदितानि। सार्वधातुक लकारेषु ऋच्छादेशे ऋच्छति इत्यादीनि रूपाणि भवन्ति। अन्येषु लकारेषु ऋटि धातोरेव रूपाणि भवन्ति। यथा लिटि आर आरतुः आरुः, लुटि अर्ता अलृटि अरिष्यति। आशीर्लिंगी गुणोर्ति संयोगाद्योः इति गुणे अर्यात् लुङि आर्षीत्। लुङि चलेः स्थाने सिजादेशं बाधित्वा अंगादेशस्तु न भवति इति श्रीधातुप्रकरणे यदुक्तं तदेव समाधानं। सर्ति शास्त्यर्तिभ्यश्च इति सूत्रेण सर्ति अर्थात श्रीधातोः, शास्ति शासधातोः, अर्ति ऋडि धातोः परस्य चलेः स्थाने अंगादेशो भवति। किन्तु तत्र शासिना साहचर्यात् सर्तिः अर्तिश्च जौहोत्यादिकौ लुप्तविकरणौ गृह्येते न तु भौवादिकौ इति उक्तं। तदेव अत्रापि समाधानमस्ति। अतएव चलेः स्थाने सिचि आर्षित आर्ष्टाम् आर्षुः इत्यादीनि रूपाणि भवन्ति। तानि सर्वाणि रूपाणि उक्तानि। अतः अग्रे वक्तव्यम्। अग्रे अस्ति ग्री घ्री सेचने। सेचने अर्थे द्वौ धातुस्तः द्वावपि ऋकारान्तौ। ग्री धातोः रूपाणि लटि गरति गरतः गरन्ति, गरसि गरथः गरथ, गरामि गरावः गरामः। लिटि जगार जग्रतुः जग्रुः। अत्र गुणो न भवति। धातोः संयोगादित्वाभावात् ऋतश्च संयोगादेर्गुणः इति सूत्रं न प्रवर्तते। केवलं तिपि सिपि मिपि गुणो भवति। तत्रापि तिपि मिपि च गुणं बाधित्वा अचोयिणीति इति वृद्धिर्भवति, सिपि गुणो भवति। अतः रूपाणि भवन्ति जगार जग्रतुः जग्रुः, गुणाभावे यण भवति। जगर्थ जग्रथुः जग्र, जगार जगर जग्रीव जग्रीम। थलितु इडागमो न भवति। क्रादिनियमेन प्राप्तस्य इडागमस्य अचस्तास्वत् थल्यनितो नित्यम् इति निषेधात् भारद्वाज नियमोपि न प्रवर्तते। यतो हि सः ऋकारान्त भिन्ने एव विकल्पेन इटं विदधाति। अयं तु ऋकारान्तः अस्ति। अतः जगर्थ इति रूपं भवति। वमयोः क्रादिनियमात् इडागमो भवति। इडागमे कृते यणि जग्रीव जग्रीम इति रूपं भवति। लुटि गर्ता गर्तारौ गर्तारः, गर्तासि गर्तास्थः गर्तास्थ, गर्तास्मि गर्तास्वः गर्तास्मः। लृटि इडागमे ऋद्धनोः स्ये इति। गरिष्यति गरिष्यतः गरिष्यन्ति, गरिष्यसि गरिष्यथः गरिष्यथ, गरिष्यामि गरिष्यावः गरिष्यामः। लोटि गरतु गरतात गरताम गरन्तु, गर गरतात गरतम गरत, गराणि गराव गराम। लङि अगरत अगरताम अगरन्, अगरः अगरतम अगरत, अगरम अगराव अगराम। विधिलिंगी गरेत गरेताम गरेयुः, गरेः गरेतम गरेत, गरेयम गरेव गरेम। आशीर्लिंगी किं भविष्यति?
वदन्तु। गुणो भविष्यति केन केन गुणो भविष्यति? केन गुणो भविष्यति? गुणोर्ति संयोगाद्यो इति सूत्रेण अर्थे भवति, संयोगादेश्च ऋदन्तस्य भवति। अयं न अर्थिः अस्ति न संयोगादि ऋदन्तः अस्ति। अतः अत्र गुणं गुणो भवितुं नार्हति। अपितु रिंग सयग लिंगशु यथा श्री धातु उक्तम अर्धातु के लिंगी यादव लिंगी रिंग आदेशो भवति। ऋकारस्य स्थाने रिंग आदेशो भवति। रिंगी प्रकृते रिंग आदेश विधान सामर्थ्यात् अकृत सार्वधातुकयोर् दीर्घः इति दीर्घोऽपि न प्रवर्तते। तेन किं रूपं भवति? गृह्यात्। गृह्यात् उक्तम लिखितम अस्ति रिंग गृह्यात्। लटी रूपम लिखितम अस्ति गरति लिटि जगार लिटि मध्यम पुरुषैक वचने थलि जगर्थ इद भावम दर्शयति। वह वे जग्रीव इटम दर्शयति। अग्रे रिंग गृह्यात् आशीर्लिंगी गुणस्य संभावनायाः अभावात् रिंगी गृह्यात् इति रूपम। तर्हि सर्वाणि रूपाणि गृह्यात् गृह्यास्तां गृह्यासु गृह्याः गृह्यास्तं गृह्यास्त गृह्यासं गृह्यास्व गृह्यास्म। लुङि अगार्षेत् शुचि वृद्धि परस्मै पदेषु इति ऋकारस्य वृद्धिर्भवति। रप्रत्यये आर आदेशो भवति। अगार्षेत् अगार्ष्टाम् अगार्षु अगार्षीः अगार्ष्टम् अगार्ष्ट अगार्षम् अगार्ष्व अगार्ष्म। लिङि अगारिष्यत् अगारिष्यताम् अगारिष्यन् अगारिष्यः अगारिष्यतम् अगारिष्यत अगारिष्यम् अगारिष्याव अगारिष्याम। गृह् धातोः रूपाणि। गृह् धातोः तस्य गृह् धातोर्विषये आचार्यैर्व्याख्यायते यद् भौवादिकस्य अस्य गृह् धातोः रूपाणि लडादिषु लकारेषु न भवन्ति न प्रयुज्यन्ते न साध्यन्ते। अस्य गृह् धातोः कानिचन एव रूपाणि भवन्ति यथा घृतं। घृतं रूपम् अस्ति अस्य गृह् धातोः। घर्मः घर्मः सूर्यतापेन उष्णकाले शरीरे यः स्वेदः आगच्छति तो सूर्यकिरणैः संतप्तः उच्यते घर्मार्तः। घर्मार्तं न तथा सुशीतलजलैः स्नानं न मुक्तावली इत्यादि। एवमेव घृणा एतादृशाः केचन शब्दाः सन्ति ये अस्य गृह् धातोः रूपाणि भवन्ति प्रयोगार्हाणि अन्यानि न। अतः लडादिषु लकारेषु अस्य रूपाणि नोच्यन्ते। गृह् धातुः जुहोत्यादौ अपि अस्ति तस्य रूपाणि भवन्ति लडादिषु। तत्र जघर्ति जघ्रितः जघ्रति इत्यादीनि रूपाणि भवन्ति। अस्य घरति घरतः घरन्ति इत्यादीनि रूपाणि न सन्ति इति व्याख्यायते। गृह् धातोः रूपाणि उक्तानि गृह् धातोः रूपाणि नैव सन्ति। अग्रे अस्ति ध्री हूर्च्छने। ऊर्च्छनं कौटिल्यं। कौटिल्ये अर्थे कुटिल व्यवहारे अर्थे अयं धातुरस्ति। अयं संयोगादिः अस्ति। संयोगादित्वात् अस्य गुणो भविष्यति। लिटि आशीर्लिङ्गि च लिटि गुणो भवति। ऋतश्च संयोगादेर्गुणः इति सूत्रेण आशीर्लिङ्गि भवति गुणोर्ति संयोगाद्योः इति सूत्रेण अस्य भविष्यति गुणः। लटि रूपाणि ध्वरति ध्वरतः ध्वरन्ति ध्वरसि ध्वरथः ध्वरथ ध्वरामि ध्वरावः ध्वरामः।
लिटि दध्वार दध्वरतु दध्वरु दध्वर्थ दध्वरतु दध्वर दध्वार दध्वर दध्वरिव दध्वरिम वमयो इडागमो भवति क्रादिनियमात् थलि इडागमो न भवति अचस्तास्वत् थलि इति निषेधात्। लुटि ध्वर्ता लृटि ध्वरिष्यति लोटि ध्वरतु लङि अध्वरत विधिलिंगी ध्वरेत आशीर्लिंगी ध्वर्यात् गुणो भवति गुणवर्ती संयोगाद्यो ध्वर्यात् ध्वर्यास्तां ध्वर्यासु ध्वर्याः ध्वर्यास्तं ध्वर्यास्त ध्वर्यासं ध्वर्यास्व ध्वर्यास्म। लिंगी इडागमे अध्वरिष्यत् अध्वरिष्यताम् अध्वरिष्यन् अध्वरिष्यः अध्वरिष्यतम् अध्वरिष्यत अध्वरिष्यम् अध्वरिष्याव अध्वरिष्याम। अग्रे श्रु गतौ गत्यर्थकः श्रु धातुः अस्ति उकारान्तः अन्यत् वर्तते दीर्घोकारान्ताः शेटो भवन्ति ऊदृढिदन्तैः ह्रस्वोकारान्ताः अनिटो भवन्ति। ह्रस्वोकारान्तेषु केचन एव शेटः सन्ति के सन्ति यौति यु धातुः यौति रु क्ष्णु नु क्षु एते धातवः सन्ति शेटः तेषु शेट्सु अयं नास्ति यूरु नुक्षु तेषु नास्ति अतः अनिट् वर्तते। श्रु धातोः लटि तिपि शपि उकारस्य गुणे अवादेशे स्रवति स्रवतः स्रवन्ति स्रवसि स्रवथः स्रवथः स्रवामि स्रवावः स्रवामः। द्रवीभूतस्य वस्तुनः नीचदेशं प्रति यत् अपसरणं तद्भवति श्रवणं। जलं प्रस्रवति घृतं स्रवति तैलं स्रवति। लिटि तिपि मिपि च ललादेशे नलि परतः गुणं बाधित्वा अचोयिनिति इति वृद्धिर्भवति। अन्येषु थलि गुणो भवति अन्येषु कित्सु प्रत्ययेषु किङिति च इति निषेधात् गुणो न भवति। तत्र किं भवति यणादेशं बाधित्वा उवङ्गादेशो भवति अचिष्णु धातु भ्रुमां योर्यं उवङ्गौ तेन रूपाणि भवन्ति। लिटि शुश्राव शुश्रुवतुः शुश्रुवुः शुश्रोथ थलि इडागमो नास्ति क्रादिनियमे नापि न भवति कुतः क्रादिभ्यः किं निषेधः भवति तर्हि क्रादिभ्यः एव क्रादिषु अयम् अस्ति क्री श्री भ्री ब्री एते चत्वारः अग्रे स्तु द्रु श्रु श्रु तत्र अयं श्रु अस्ति एभ्यः अन्यस्य भवति इडागमः अतः श्रु धातोः इडागमो न भवति न थलि भवति नापि वमयोर्भवति। क्रादीनां लिटि इडागमो नैव भवति कस्यापि प्रत्ययस्य। तर्हि थलि रूपमुक्तं शुश्रोथ थलि परे उकारस्य गुणो भवति अग्रे शुश्रुवथुः शुश्रुव मिपि शुश्राव शुश्रव वे मे च शुश्रुव शुश्रुम सर्वाणि रूपाणि जातानि शुश्राव शुश्रुवतु शुश्रुवुः शुश्रोथ शुश्रुवतुः शुश्रुव शुश्राव शुश्रव शुश्रुव शुश्रुम
एक वचने शुश्रव, द्विवचने शुश्रुव, उकार मात्रायाः एव अंतरं वर्तते। लुटि उकारस्य गुणे तासि परे अनिट्त्वात् इडागमा भावे रूपाणि भवन्ति। श्रोता श्रोतारौ श्रोतारः, श्रोतासि श्रोतास्थः श्रोतास्थः, श्रोतास्मि श्रोतास्वः श्रोतास्मः। लिटि श्रोष्यति श्रोष्यतः श्रोष्यन्ति, श्रोष्यसि श्रोष्यथः श्रोष्यथः, श्रोष्यामि श्रोष्यावः श्रोष्यामः। यथा श्री घ्री इत्यादिषु स्यस्य इडागमो जातः ऋद्धनोः स्ये, तथा अत्र तु न भवति। ऋकारान्तात् धातोः परस्य स्यस्य इडागमो भवति। लिटि रूपाणि उक्तानि। अग्रे लोटि स्रवतु स्रवतात् स्रवतां स्रवन्तु, स्रव स्रवतात् स्रवतं स्रवत, स्रवाणि स्रवाव स्रवाम। लङि अस्रवत् अस्रवताम् अस्रवन्, अस्रवः अस्रवतम् अस्रवत, अस्रवम् अस्रवाव अस्रवाम। विधिलिङ्गि स्रवेत् स्रवेतां स्रवेयुः, स्रवेः स्रवेतं स्रवेत, स्रवेयं स्रवेव स्रवेम। आशीर्लिङ्गि उकारस्य दीर्घो भवति, केन? अकृत् सार्वधातुकयोर्दीर्घः, अजन्ताङ्गस्य दीर्घो भवति। यादौ प्रत्यये परे न तु कृत् सार्वधातुकयोः, अकृत् सार्वधातुकयोः इत्युक्तम्। अतः आर्धातुके लिङि आशीर्लिङि अजन्तं यत् अंगम श्रु इति तस्य दीर्घो भवति, अलोन्त्यस्य इति अन्त्यस्य उकारस्य भवति। रूपाणि भवन्ति श्रूयात् श्रूयास्तां श्रूयासु, श्रूयाः श्रूयास्तं श्रूयास्त, श्रूयासं श्रूयास्व श्रूयास्म। अग्रे लुङि लकारे, लुङि लकारे च्लिलुङि इति च्लौ, तस्य स्थाने च्लेः सिच् इति सिजादेशे प्राप्ते तं बाधित्वा अत्र चङादेशो भवति। च्लेः स्थाने चङादेशो भवति। सूत्रमस्ति णि श्री द्रुश्रुभ्यः कर्तरि चङ्। तत्र परिगणितेषु धातुषु अयं श्रु धातुः अस्ति। णि ण्यन्तः, ततः श्री द्रु श्रु, श्रु अयमेव अस्ति। तो श्रु धातोः परस्य चिलेः स्थाने चङादेशो भवति। चङि अनुबन्धलोपे हकारः अवशिष्यते। चङि परे धातोर् द्वित्वं भवति। तो श्रु इत्यस्य द्वित्वे श्रु श्रु अ इति रूपं भवति। पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिः शेषः इति हलादिशेषेण रेफ लोपे सु इति अवशिष्यते। सु श्रु अ अंगस्य अडागमः असुश्रु अ। अग्रे प्रत्ययाः सन्ति तिप् तस् इत्यादयः। तिपः इकार लोपे अश्रुश्रु अ त। धातोः उकारस्य सार्वधातुकार धातुकयोः इति गुणः प्राप्तः। तस्य चङः ङित्वात् किङिति च इति निषेधो जायते। ततः असुश्रु अ इति अस्ति अंगम। इदम् अंगम अस्ति लघुपदम्। अन्त्यः वर्णः कः? अकारः। तस्मात् पूर्वः कः? उकारः। सः उपधासंज्ञकः, स च लघुः वर्तते। अतः लघुपदम् अंगम् अस्ति। तस्य लघुपदाङ्गस्य तिपि परे गुणः प्राप्तः। तिपि परे असुश्रु अ इति अंगम इदं लघुपदम्
लघुपधस्य अंगस्य परः प्रत्ययः कः अस्ति? तिप्। सः अस्ति किद् भिन्नः। सः न कित् अस्ति न ङित् अस्ति। अतः तस्मिन् परतः लघुपधस्य अंगस्य गुणः प्राप्तः अस्ति। किंच चङि अकारः अवशिष्टः, सः प्रत्ययः अस्ति। तस्मिन् प्रत्यये परतः असुश्रु इत्यस्य अंगस्य उबंग आदेशोपि प्राप्तः। अचिष्णु धातु भ्रुवां योरिङ् उबगौ, उबंगादेशोपि प्राप्तः, गुणोपि प्राप्तः। तत्र केन भवितव्यं? गुणेन वा उबंगादेशेन वा? केन भाव्यं? तत्र उच्यते ग्रंथकारेण किं? लघुपदगुणात् अंतरंगत्वात् उबंग। गुणं बाधित्वा उबंग भवति। कथं गुणं बाधित्वा उबंग भवति? उच्यते अंतरंगत्वात्। गुणः बहिरंगः अस्ति, उबंग अंतरंगः अस्ति। कथं? गुणं प्रति निमित्तं किम् अस्ति? तिप् प्रत्ययः, स बहिर्भूतः अस्ति। उमंगादेशं प्रति निमित्तं किम् अस्ति? अजादिः प्रत्ययः, अङ् चङ् इत्यस्य अकारः, सः तिपः अंतर्भूतः अस्ति। चङः अपेक्षया तिप् बहिर्भूतः, अतीव अपेक्षया अङ् चङ् अंतर्भूतः अस्ति। अतः अंतर्भूत निमित्तकत्वात् उबंग अंतरंगम, बहिर्भूत निमित्तकत्वात् गुणः बहिरंगः। तेन बहिरंगम गुणं बाधित्वा अंतरंगः उमंगादेशः प्रवर्तते। तेन उकारस्य उमंगादेशे असुश्रुव अत सम्मेलने असुश्रुवत् इति रूपम्। एवमेव अन्येष्वपि प्रत्ययेषु असुश्रुवत्, अशुश्रुवताम्, अशुश्रुवन्, अशुश्रुवः, अशुश्रुवतम्, अशुश्रुवत, अशुश्रुवम्, अशुश्रुवाव, अशुश्रुवाम इति रूपाणि। लिङ्गि अत्र तु स्यस्य इडागमो नास्ति। स्ये परे धातोः गुणो भवति, तर्हि रूपाणि भवन्ति अश्रोष्यत्, अश्रोष्यताम्, अश्रोष्यन्, अश्रोष्यः, अश्रोष्यतम्, अश्रोष्यत, अश्रोष्यम्, अश्रोष्याव, अश्रोष्याम। एवं च श्रु धातोः रूपाणि संजातानि। अग्रे वक्तव्यं किम्? अत्रैव भवतु विरामः, भवतु अत्रैव पाठविरामः क्रियते। ओम शांति शांति शांति।